श्रीगुरुभ्यो नमः। हरेः ॐ वायव्यग्श्वेतमालभेतभौतिकामो वायुर्वेक्षेपिष्ठा देवता वायुमेव स्वेन भागधेयेनोपधावते स एवेनं भौतिङ्गमगति भवत्येवादिक्षिप्रा देवतेत्याहुस्सेनमेश्वरा प्रातः गित्येतमेव सन्तं वायवे निगत्पद आलभेत निगद्वा अस्य धृतर्धित एव भौतिमुपेत्यप्रदाहाय भवत्येव वायवे निगत्पद आलभेत ग्रामकामो वायुर्वायुमाः प्रजानस्योताने निगते वायुमेव निगत्पन्तग्स्वेन भागधेयेनोपधावते एवास्मि प्रजानस्योतान यच्छति ग्राम्येव भवति निगत्पते भवति ध्रुवा एवास्मा अनपगाः करोति वागवे निगत्पत आलभेत प्रजाकामः प्राणो वे वायुरपानो निगत्प्राणापानो खलु वा एतस्य प्रजाया अपक्रामतो योलं प्रजागीसन् प्रजान्न विन्दते वायुमेव निगत्पन्तग्स्वेन भागधेयेनोपधावते स एवास्मि प्राणापानाभ्यां प्रजां प्रजनयति विन्दते प्रजां वायवे निगत्पत आलभेत ज्योगामगा प्राणो वे वायुरपानो निगत्प्राणापानो खलु वा एतस्मादपक्रामतो यस्य ज्योगामगति वायुमेव निगत्पन्तग्स्वेन भागधेयेनोपधावते स एवास्मिन् प्राणापानो दधात्युदगदेतासुरभवति जीवत्येव प्रजापतिर्वा इदमेक आसेत्सोकामगतप्रजाः पशोऽन्सृजेगेते स आत्मनोपपामुदक्षिदत्तामग्नो प्रागण्ठा ततोजस्तो परस्समभवत्तग्स्वागे देवताया आलभत ततो वै स प्रजाः पशो न सृजतयः प्रजाकामः पशुकामस्यात् स एतं प्राजापत्यमजन्तु परमालभेत प्रजापतिमेव स्वेन भागधेये नोपधावति स एवास्मि प्रजां पशून् प्रजनयते यक्ष्मश्नस्तत्पुरुषाणागुं रूपं यत्तो परस्तदश्वानाङ्गदन्यतो दन्तद्गवाङ्गदव्यायवशफास्तदवेन यददस्तदजानामेतावन्तो वे ग्राम्याः पशवस्तान् रूपेणैवावरुन्धे सोमापोष्णन्त्रैतमालभेत पुषकामोद्भो वा अजागे स्तनो नानैव द्वाविभिजागेते ऊर्जं पुष्टिं तृतीयकस्सोमापोषणावेव स्वेन भागधेयेनोपधावति तावेवास्मि पशून् प्रजनगतः सोमो वे रेतोधाः पूषा पशूना प्रजनयिता सोम एवास्मे रेतो दधाति पूषा पशून् प्रजनयत्योदुम्बरो यूपो भवत्यूर्ग्वा उदुम्बर ऊर्क्वशव ऊर्जैवास्मा ऊर्जं पशूनवरुन्धे प्रजापतिः प्रजा असृजतता अस्मात् सृष्टाः पराचीरायन्ता वरुणमगच्छन्ता अन्वैत्ताः पुनरगाचत ता अस्मेन पुनरददाच्छोऽब्रवेद्वरं वृणेष्वाथ मे पुनर्देहेति तासां वरमालभत स कृष्ण एकशितिपादभवद्यो वरुणगृहे तस्यात् स एतं वारुणं कृष्णमेकशितिपा तमालभेत वरुणमेव स्वेन भागधेयेनोपधावते स एवेनं वरुणपाशान् मुञ्चति कृष्ण एकशितिपाद्भवति वारुणो ह्येहिदेवतया समृद्धि सुपरभानरासुरस्सोरयन् तमसा विध्यत्तस्मै देवाः प्रागश्चित्तिमेच्छन्तस्य यत्प्रथमन्तमोपाघ्न सा कृष्णाविरभवद्यद्वितीयकुं सा फल्गुनी यत्तृतीयकुं सा पल्लक्षे तद्ध्यस्तादपाकृन्तान् छाविरविषासमभवत्ते देवा ब्रुवन्देव पशुरुवा अयगुं समभोत्कस्मा इममालभ्यामः यत्यथवेतर्ह्यल्पा पृथिव्यासे जाता ओषधकस्तामबिम्बकामादित्येभ्यः कामायालभन्त ततो वा अप्रथत पृथिव्यजायन्तोषधको यः कामगेत प्रथेगपशुभ्यः प्रजगाजागे स एतामबिम्बकामादित्येभ्यः कामायालभेतादित्यानेव कामस्वेन भागधेयेनोपधावते त एवेनं प्रथयन्ति पशुभ्यः प्रजगाजनगन्ति सा वादित्यो न व्यरोचत तस्मै देवाः प्रागश्चित्तिमेच्छन्तस्मा एतामलः आलभन्ताग्नेगीं कृष्णग्रीवेगुं तगुं हितामैन्द्रे कुश्वेताम्बारहस्पत्या ताभिरेवास्मिन् ऋचमदधर्गो ब्रह्मवर्चसकामस्य तस्मा एतामलः आलभेताग्नेगीं कृष्णग्रीवेगुं तगुं हितामैन्द्रे कुश्वेताम्बारहस्पत्यामेता एव देवता स्वेन भागधेयेनोपधावति ता एवास्मिन् ब्रह्मवर्चसं दधति ब्रह्मवर्चस्येव भवति वसन्ता प्रातराग्नेगीं कृष्णग्रीवीमालभेत ग्रीष्मे मध्यन्दिने सुगुंहितामैन्द्रियगुं शरद्यपराह्णे श्वेताम्बारहस्पत्यान्त्रेणि वा आदित्यस्य तेजागुं च वसन्ता प्रातरग्रीष्मे मध्यन्दिने शरद्यपराह्णे यावन्त्येव तेजागुं हितान्येवावरुन्धे संवत्सरं पर्यालभ्यन्ते संवत्सरो वै ब्रह्मवर्चसस्य प्रदाता संवत्सर एवास्मि ब्रह्मवर्चसं प्रगच्छति ब्रह्मवर्चस्येव भवति गर्भिणयो भवन्तीन्द्रियं वे गर्भगिन्द्रियमेवास्मिन् दधति सारस्वतीं मेषीमालभेत य ईश्वरो वाचो वदितोः सन्वाचन्नवदेद्वाग्वे सरस्वती
स्त्रीमेव स्वेन भागधेयेनोपधावति सैवास्मिन् वाचं दधाति प्रवदिता वाचो भवत्यपन्यते भवति तस्मान्मनुष्याः सर्वा वाचं वदन्त्याग्नेयं कृष्णग्रीवमालभेत सौम्यम् अभ्रञ्योगामगाव्यज्ञं वा एतस्य शरीरं गच्छते सोमकुम्रसोऽगस्त्यज्योगामगत्यग्नेरेवास्य शरीरन्निष्क्रीणाति सोमाद्रसमुदगदेतासुरभवति जीवत्येव सौम्यम् अभ्रुमालभेताग्नेयं कृष्णग्रीवं प्रजाकामः सोमो वीरेतोधा अग्निः प्रजानां प्रजनगिता सोम एवास्मे रेतो दधात्यग्निः प्रजां प्रजनगिति विन्दते प्रजामाग्नेयं कृष्णग्रीवमालभेत सौम्यम् अभ्रञ्यो ब्राह्मणो विद्यामनोच्य न विरोचेत किदाग्नेयो भवति तेज एवास्मिन् तेन दधाति यत्सौम्यो ब्रह्मवर्तिसन्ध्येन कृष्णग्रीव आग्नेयो भवति तम एवास्म वहन्ति श्वेतो भवति रुचमेवास्मिन् दधाति बभ्रः सौम्यो भवति ब्रह्मवर्तिसमेवास्मिन् द्विषिन्दधात्याग्नेयं कृष्णग्रीवमालभेत सौम्यम् अभ्रुमाग्नेयं कृष्णग्रीवं पुरोधाय स्पर्धमाण आग्नेयो वै ब्राह्मणः सौम्यो राजन्योभितः सौम्यमाग्नेयो भवतस्तेजसेव ब्रह्मणो भगतो राष्ट्रं परिगृह्णात्येकधातमा वृन्ते पुर एनन्दधते देवासुरा येषु लोकेष्वस्पर्धन्त एतं विष्णुर्वामनमपश्यत्तग्स्वागे देवताया आलभत ततो वै स इमां लोकानभ्यजगद्वैष्णवं वामनमालभेत स्पर्धमानो विष्णुरेव भूत्वेमां लोकानभिजगते विषम आलभेत विषमाहि वहि मे लोकाः समृद्ध्या इन्द्रागमन्युमते मनस्पते ललामं प्राशङ्गमालभेत सङ्ग्रामे सङ्गत्तगिन्द्रगेण वै मन्युना मनसा सङ्ग्रामं जगतीन्द्रमेव मन्यमन्तं मनस्वन्तग्स्वेन भागधेयेनोपधावते स एवास्मिन्निन्द्रियं मन्यं मनो दधाति जगति तुकुं सङ्ग्राममिन्द्रागमरुत्वते पृष्टितक्षमालभेत ग्रामकामगिन्द्रमेव मरुत्वन्तग्स्वेन भागधेयेनोपधावते स एवास्मेन भागधेयेनोपधावति स एवास्मेन भागधेयेनोपधावति स एवास्मि स एवास्मि प्रजां सुजातान् प्रगच्छति यादृशभस्तेन इन्द्रो यत्प्रश्नेस्तेन मारुतस्तमध्ये पश्चात् पृष्टितक्षो भवति पश्चादन्ववसागिने मेवास्मे विशङ्करोति सौम्यम् अभ्रुमालभेतान्नकामः सौम्यं वा अन्नगुं सोममेव स्वेन भागधेयेनोपधावति स एवास्म अन्नं प्रगच्छत्यन्नाद एव भवति वप्रोर्भवत्येतद्वा अन्नस्य रूपकं मध्ये सौम्यम् अभ्रुमालभेत गमलगुं राज्याकसन्तकुं राज्यन्नोपणमेत् सौम्यं वे राज्यगुं सोममेव स्वेन भागधेयेनोपधावते स एवास्मि राज्यं प्रगच्छत्युपैनकुं राज्यन्नमते मब्रोर्भवत्येतद्वे सोमस्य रूपकुं समृद्ध्या इन्द्रागप्रत्रतुरे ललामं प्राशङ्गमालभेत कृतश्रीः प्रतिष्ठाकामः पाप्मानमेव प्रत्रन्तीर्त्वा प्रतिष्ठां गच्छतीन्द्रायाभिमातग्ने ललामं प्राशङ्गमालभेत गः पात्मना गृहेत स्यात् पाप्मा वा अभिमातिरिन्द्रमेवाभिमातिहनग्स्वेन भागधेयेनोपधावते स एवास्मात् पाप्मानमभिमातिं प्रणुदत इन्द्रागवज्रिणे ललामं प्राशङ्गमालभेत यमलगुं राज्यागसन्तकुं राज्यन्नोपनमेदिन्द्रमेव वज्रिणग्स्वेन भागधेयेनोपधावते स एवास्मि वज्रं प्रगच्छत्युपैनकुं राज्यन्नमति नलामः प्राशङ्गो भवत्येतद्वे वज्रस्य रूपकुं समृद्धि स एवास्मे वज्रं प्रगच्छति सगेनं वज्रो भूत्यागन्ध उपैनकुं राज्यन्नमति नलामः प्राशङ्गो भवत्येतद्वे वज्रस्य रूपकुं समृद्धि असावादित्यो न व्यरोचत तस्मै देवाः प्रागस्तित्यमैच्छन्तस्मा एतान् दशर्षभामालभन्ततगैवास्मिन् च मदधर्गो ब्रह्मवर्चसकामस्य तस्मा एतान् दशर्षभामालभेतामुमेवादित्यग्स्वेन भागधेयेनोपधावते स एवास्मिन् ब्रह्मवर्चसं दधाति ब्रह्मवर्चस्येव भवति वहन्ता प्रातस्त्रीङ्गलामानालभेत ग्रीष्मे मध्यन्दिने त्रींशति पृष्ठान् छरद्यपराह्ने त्रींशति वारान् त्रीणि वा आदित्यस्य तेजागुंसि वसन्ता प्रातरग्रीष्मे मध्यन्दिने शरद्यपराह्ने गावन्त्येव तेजागुं नुतान्येवावरुन्धे त्रगस्त्रग आलभ्यन्तेऽपि पूर्वमेवास्मिन् तेजो दधाति संवत्सरं पर्यालभ्यन्ते संवत्सरो वै ब्रह्मवर्चसस्य प्रदाता संवत्सर एवास्मि ब्रह्मवर्चसं प्रगच्छति ब्रह्मवर्चस्येव भवति संवत्सरस्य परस्तात् प्राजापत्यङ्गद्रमालभेत प्रजापतिः सर्वा देवतास्वेव प्रतिष्ठति यदि विभीगात् दुश्चरमा भविष्यामि सोमा पौष्णग्श्याममालभेत सौम्यो वै देवतगा पुरुषः पौष्णाः प्रखभस्वगैवास्मे देवतगा प्रखभस्वचं करोते न दुश्चरमा भवति देवाश्च वेगमश्चास्मिन् लोके स्पर्धन्त स यमो देवानामिन्द्रिं वीर्यमयुवत तद्यमस्य यमन्तन्ते देवा अमन्यन्त यमो वा इदमभोद्यद्वयग्स्मगिदते प्रजापतिमुपाधाव स एतो प्रजापतिरात्मन उक्षपशो निरममेत ते देवा वैष्णावरुणे मृगामालभन्त इन्द्रमुक्षाणन्तं वरुणेनैव ग्राहयित्वा विष्णुनागग्नेन प्राणुदन्त इन्द्रेणैवास्येन्द्रियमपञ्चतगो
भ्रातृविवाञ्छाच्छ स्पर्धमानो वैष्णवरुणे मृगामालभेत इन्द्रमुक्षाणं वरुणेनैव भ्रातृव्यङ्ग्राहयित्वा विष्णुनागेन प्रणुदत ऐन्द्रेणैवास्येन्द्रिकं वृङ्क्ते भवत्यात्मना परास्त्य भ्रातृव्यो भवति इन्द्रो वृत्रमहन्तं वृत्रो हतषोडशभिर्भोगैरसिना तस्य वृत्रस्य शीर्षतो गावकुदागन्तावेदेश्यो भवन्तासां ऋषभो यघनेनो दैत्यमिन्द्रो चागच्छो मन्यतयो वा इममालभेतमुच्येतास्मा पाप्मनगिरि स आग्नेयं कृष्णग्रीवमालभतैन्द्रमृषभन्तस्याग्निरेव स्वेन भागधेके नोपसृतश्रोडकधा वृत्रस्य भोगानप्यदहदैन्द्रेणेन्द्रियमात्मन्नधत्तगः पात्मना गृहेतस्य छ आग्नेयं कृष्णग्रीवमालभेतैन्द्रमृषभमग्निरेवास्यस्मेन भागधेके नोपसृतः पाप्मानमपि दहत्यैन्द्रेणेन्द्रियमात्मन्धत्ते पाप्मनमपि दहत्यैन्द्रेणेन्द्रियमात्मन्धत्ते मुच्यते पाप्पुणा भवत्येव द्यावा पृथिव्यां धेनुमालभेतद्योगपरुद्धो न गौरिः वा एषो प्रतिष्ठितो छेषद्योगपरुद्धो द्यावा पृथिवी एव स्वेन भागधेयेनोपधावति ते एवेनं प्रतिष्ठाङ्गमगतः प्रत्येव तिष्ठति परिगारिणे भवति परिगारे पश्येतस्य राष्ट्रङ्गोद्योगपरुद्धः स्मृद्धेवागव्यं वत्समालभेत वागुर्वा अनगोर्वत्सकमेव एतस्मै लोका पशुष्का विडपशुष्का छेषद्योगपरुद्धो वागमेव स्वेन भागधेयेनोपधावति धावते स वेन भागधेयेनोपधावति स एवास्मागिमान् लोकान् विषं प्रदापकति प्रास्मागिमे लोकास्तवन्द्यभुञ्जत्येदं विडपतिष्ठते इन्द्रो बलस्य बिलमपूर्णोत्सग उत्तमः पशुरासेत्तं पृष्ठं प्रति सङ्गृह्योदक्षितत्तकं सहस्रं पशवो नोदाक स उन्नतो भवत्यः पशुकामस्यात् स एतमैन्द्रमुन्नतमालभेतेन्द्रमेव स्वेन भागधेयेनोपधावते स एवास्मै पशून् प्रगच्छति पशुमानेव भवत्युन्नतो भवति साहस्री वा एषा लक्ष्मी गदुन्नतो लक्ष्मीगैव पशूनवरुन्धे यथा सहस्रं पशून् प्राप्नुगातसवैष्टमं वामनमालभेतैतस्मिन् वेतच्छहस्र मध्यतिष्ठत्तस्मादेष वामनः समेषतः पशुभ्य एव प्रजातेभ्यः प्रतिष्ठां दधाते को रहति सहस्रं पशून् प्राप्तुमित्याहोरहोरात्राण्येव सहस्रकुं सम्पाद्यालभेदपशवो वा अहोरात्राणि पशूनेव प्रजाता प्रतिष्ठाङ्गमगत्योषधेभ्यो वेहतमालभेदप्रजाकाम ओषधयो वा एतं प्रजागे परिबाधन्ते योलं प्रजागे सन्पजान्न विन्दते वागमेव निगत्वन्तग्स्वेन भागधे योलं प्रजागे सन्पजान्न विन्दते योलं प्रजागे सन्पजान्न विन्दत ओषधय योलं प्रजागे सन्पजान्न विन्दत ओषधयः खलु वा एतस्यैषूतमुपघ्नन्ते या वेहद्भवत्योषधेरेव स्वेन भागधेयेनोपधावते ता एवास्मै स्वाद्योनेः प्रजां प्रजनयन्ति विन्दते प्रजामापो वा ओषधयो सत्पुरुष आप एवास्मा असतस्सद्दति तस्मादाहुरगस्त्येवं वेदगस्त्यनापस्त्वा वा सदस्सद्दतीत्यैन्द्रियगुं सूतवशामालभेत भौतिकामो जातो वा एष गोलम्भोत्येसन् भवतिन्न प्राप्नोतीन्द्रं खलु वा एषा सूत्वावशा भवतीन्द्रमेव स्वेन भागधेयेनोपधावते स एवेनं भौतिङ्गमगिति भवत्येव योगं सूत्वावशास्य तमेन्द्रमेवालभेतैतद्वावतिन्द्रियोगं साक्षादेवेन्द्रियमवरुन्ध ऐन्द्राग्नं पुनरुत्सृष्टमालभेत य आतृतीगात् पुरुषात् स्वामन्नपवेद्विच्छिन्नो वा एतस्य समपेथो गो ब्राह्मणः सन्नातृतीगा पुरुषात् स्वामन्नपतीन्द्राग्नि एव स्वेन भागधेयेनोपधावते तावेवास्मै सोमपेथं प्रगच्छत उपेनगुं सोमपेथो नमते यदैन्द्रो भवतीन्द्रिकं वे सोमपेथ इन्द्रिकमेव सोमपेथमवरुन्धे यदा आग्नेयो भवत्याग्नेयो वे ब्राह्मणस्वामेव देवतामनुसन्तनोति पुनरुच्छ्रष्ट भवति पुनरुच्छ्रष्टगिवह्येतस्य समपेथस्य मध्ये ब्राह्मणस्पत्यन्तो परमालभेताभ्यचरं ब्रह्मणस्पतिमेव स्वेन भागधेयेनोपधावते स्मा एवेनमावृष्टिति ताजगार्तिमार्च्छितो पुरो भवति क्षुरपविर्वा एषा लक्ष्मी गत्तो परस्मध्ये स्फ्यो योपो भवति वज्रो वे स्फ्यो वज्रमेवास्मै प्रहरति शर्मगं बर्हिष्णात्येवेनं वेभेतकगित्वा भिणत्येवेनं बारहस्पत्युगं शुचिपृष्ठमालभेत ग्रामकामो यः कामगेति पृष्ठकुन्दमानानागस्यामिति बृहस्पतिमेव स्वेन भागधेयेनोपधावते स एवेनं पृष्ठकुन्दमानानां करोति ग्राम्येव भवति शुचिपृष्ठो भवति बारहस्पत्यो ह्यहिदैवतक मृद्धे पौष्णग्ष्याममालभेतान्नकामोन्नं वे पूषापूषणमेव स्वेन भागधेयेनोपधावते स एवास्मा अन्नं प्रगच्छत्यन्नाद एव भवति श्यामो भवत्येतद्वा अन्नस्यरूपकुन्दमध्ये मारुतं वृष्टिमालभेतान्नकामोन्नं वे मरुतो मरुत एव स्वेन भागधेयेनोपधावते
केनोपधावते त एवास्मा अन्नं प्रगच्छन्त्यन्नाद एव भवते वृष्टिर्भवत्येतद्वान्नस्य रूपकं समृद्ध्या ऐन्द्रमरुणमालभेतेन्द्रियकामगिन्द्रमेव स्वेन भागधेयेनोपधावते स एवास्मिन्निन्द्रियेण धातेन्द्रिकाव्येव भवत्यरुणो भ्रूमान् भवत्येतद्वा इन्द्रस्य रूपकं समृद्धे सावित्रमुपध्वस्तमालभेत सनिकामस्य वितावे प्रसवानामीशे सवितारमेव स्वेन भागधेयेनोपधावते स एवास्मि सनिं प्रसवति दानकामा अस्मे प्रजा भवन्त्युपध्वस्त्वा भवति सावित्रो ह्यहिदैवतगा समर्ध्ये वैश्वदेवं बहुरूपमालभेतान्न कामो वैश्वदेवं वान्नं विश्वानेव देवा स्वेन भागधेयेनोपधावति त एवास्मा अन्नं प्रगच्छन्त्यन्नाद एव भवति बहुरूपो भवति बहुरूपगृह्यन्नुकं समर्ध्ये वैश्वदेवं बहुरूपमालभेत ग्रामकामो वैश्वदेवा वेश जाता विश्वानेव देवा स्वेन भागधेयेनोपधावते त एवास्मे जातान् प्रगच्छन्ति ग्राम्येव भवति बहुरूपो भवति बहुदेवत्यो ओ ह्यहितमर्ध्ये प्राजापत्यन्तो परमालभेतकस्यानाज्ञातमिव योगामगे प्राजापत्यो वे पुरुष प्रजापतिः खलु वे तस्य वेदकस्यानाज्ञातमिवद्यो गामगति प्रजापतिमेव स्वेन भागधेयेनोपधावते स एवेदं तस्मात् श्रामान्मुञ्चतितो परो भवति प्राजापत्यो ह्यहिदैवतगा समृद्धि षट्कारो वेगायत्रिकेशरोच्छिनत्तस्येरसपरापतत्नं बृहस्पतिरुपागह्णाच्छाख च पृष्ठावशा भवद्यो द्वितीयः परापतत्तं मित्रावरुण उपागह्णेता पुंसाद्विरूपावशा भवद्यस्तृतीयः परापतत्तं विश्वे देवा उपागह्णाच्छावहरूपावशा भवद्यश्चतुर्थः परापत स पृथिवीं प्रावहत्तं बृहस्पतिरभ्यगह्णादस्मेवायं भोगागेते स उक्षवशः समभवद्यल्लोहितं परापतत्तद्रुद्र उपागह्णाच्छा रौद्रे रोहिणे वशा भवद्वारहस्पत्यागुंहितपृष्ठामालभेद ब्रह्मवर्तितकामो बृहस्पतिमेव स्वेन भागधेयेनोपधावते स एवास्मिन् ब्रह्मवर्त्य सन्दधाति ब्रह्मवर्त्यस्येव भवति छन्दसां वा एष रसो यद्वशारसयव खलु वे ब्रह्मवर्त्य सञ्छन्दसामेव रसेन रसं ब्रह्मवर्त्यतमवरुन्धे मैत्रावरुणेन्द्विरूपामालभेत टिकामो मैत्रं वा अहर्वारुणे रात्रिरहोरात्राभ्यां खलु वे पर्जन्यो वर्षति मित्रावरुणावेव स्वेन भागधेयेनोपधावते तावेवास्माहोरात्राभ्यां पर्जन्यं वर्षयतश्छन्दसां वा एषरसो यद्वशारसयव खलु वे वृष्टिश्छन्दसामेव रसेन रसं वृष्टिमवरुन्धे मैत्रावरुणेन्द्विरूपामालभेत प्रजाकामो मैत्रं वा अहर्वारुणे रात्रिरहोरात्राभ्यां खलु वे प्रजाः प्रजागन्ते मित्रावरुणावेव स्वेन भागधेयेनोपधावते तावेवास्माहोरात्राभ्यां प्रजां प्रजनयतश्छन्दसां वा एषरसो यद्वशारसयव खलु वे प्रजाछन्दसामेव रसेन रसं प्रजामवरुन्धे वैश्वदेवीं बहुरूपामालभेतान्न कामो वैश्वदेवं वान्नं विश्वानेव देवा स्वेन भागधेयेनोपधावते स्वेन भागधेयेनोपधावति त एवास्मा अन्नं प्रगच्छन्त्यन्नाद एव भवति छन्दसां वा एष रसो यद्वशारसयव खलु वा अन्नं छन्दसामेव रसेन रसमन्नमवरुन्धे वैश्वदेवीं बहुरूपामालभेत ग्रामकामो वैश्वदेवा वै स जाता विश्वानेव देवान् स्वेन भागधेयेनोपधावते त एवास्मे स जातान् प्रगच्छन्ति ग्राम्येव भवति छन्दसां वा एष रसो यद्वशारसयव खलु वै स जाताश्छन्दसामेव रसेन रसोकं स जातानवरुन्धे वारहस्पत्यमुक्षवशमालभेत ब्रह्मवर्तितकामो बृहस्पतिमेव स्वेन भागधेयेनोपधावते स एवास्मिन् ब्रह्मवर्त्य सन्दधाति ब्रह्मवर्त्यस्येव भवति स एवास्मिन् ब्रह्मवर्त्य सन्दधाति ब्रह्मवर्त्यस्येव भवति वशं वा एह चरति दुःखावशकिव खलु वे ब्रह्मवर्त्य संवशेनैव वशं ब्रह्मवर्त्य समवरुन्धे रौद्रेगं रोहिणीमालभेताभिचरन् रुद्रमेव स्वेन भागधेयेनोपधावते स्मा एवेनमावृष्टिताजगार्तिमार्चते रोहिणी भवति रौद्री ह्येषा देवतका समृद्धेभ्यो यूपो भवति वज्रोवेभ्यो वज्रमेवास्मे प्रहरति शर्मगं प्रहिष्णात्येवेनं वेभीतकगित्वा भिडत्येवेनं असावादित्यो न व्यरोचत तस्मै देवाः प्रागस्तिमेच्छन्तस्मा एतागुं सौरे ग्ष्मेतां मृगामालभन्तके तस्मा एतागुं सौरे ग्ष्मेतां मृगामालभन्तकेवास्मिन् रुचमदधर्गो ब्रह्मवर्चसकामस्य तस्मा एतागुं सौरे ग्ष्मेतां मृगामालभेतामुमेवादित्यग्स्वेन भागधेयेनोपधावते स एवास्मिन् ब्रह्मवर्त्य सन्दधाति ब्रह्मवर्त्यस्येव भवति वैल्वो यूपो भवत्यसो वा आदित्यो गतो जागत अतो बिल्व उत तिष्ठत्सगोऽन्येव ब्रह्मवर्त्यसमवरुन्धे ब्राह्मणस्पत्या मभ्रुकर्णे मालभेताभिचरन्मारुणन्दशकपालं पुरस्तान्निरवपेद्वरुणेनैव भ्रातृव्यङ्ग्राहकृत्वा ब्रह्मणास्तृणुते वभ्रुकर्णे भवत्येतद्वे ब्रह्मणो रूपकं समृद्धेभ्यो यूपो भवति वज्रोवेभ्यो वज्रमेवास्मै प्रहरति शर्मगं बर्हिष्णात्येवेनं वेभेतकगित्वाभिणत्येवेनं वैष्णवं वामनमालभेत यज्ञो नोपणमेद्विष्णुर्वेज्ञो विष्णुमेव स्वेन भागधेयेनोपधावते स एवास्मै यज्ञं प्रगच्छत्युपैनं यज्ञो नमति वामनो भवति वैष्णवो ह्यहि देवतगा समृद्धे त्वाष्ट्रं वडममालभेत पिशुकामस्त्वष्टावेव शोण मिथुनानां प्रजनगिता त्वष्टारमेव स्वेन भागधेयेनोपधावते स एवास्मै पशोन्मुथुना
प्रजनयति प्रजा हि वा एतस्मिन् बहवः प्रविष्टा अथेषपमान् छन्वनपः साक्षादेव प्रजां पशो न वरुन्धे मैत्रग्युष्वेतमालभेदसङ्ग्रामे सङ्गत्ते समयकामो मित्रमेव स्वेन भागधेयेनोपधावते एवेनं मित्रेण सन्नयति विशालो भवति व्यवसागत्येवेनं प्राजापत्यं कृष्णमालभेत इष्टिकामः प्रजापतिर्वे वृष्ट्या ईशे प्रजापतिमेव स्वेन भागधेयेनोपधावति स एवास्मि पर्जन्यं वर्षयति कृष्णो भवत्येतद्वे वृष्टिरूपकं रूपेणैव वृष्टिमवरुन्धे शबलो भवति विद्युतमेवास्मि जनयत्वा वर्षगत्यवा शृङ्गो भवति वृष्टिमेवास्मि निगच्छते वरुणगुं सुषुवानमन्नाद्यन्नोपानमत्स एतां वारुणीं कृष्णां भगामपश्यत्तागस्वागे देवताया आलभत ततो वैतमन्नाद्यमुपानमद्यमलमन्नाद्यागसन्तमन्नाद्यन्नोपनमेत्स एतां वारुणीं कृष्णां भगामालभेत वरुणमेव स्वेन भागधेयेनोपधावते स एवास्मान्नं प्रगच्छत्यन्नाद एव भवति कृष्णा भवति वारुणेश्येषा देवतगा वृद्ध्ये मैत्रग्विश्वेतमालभेत वारुणं कृष्णमपाञ्चोषधेनाञ्च दन्धावन्नकामो मैत्रेर्वा वषधगो वारुणेरापोपाञ्च खलु वा वषधेनाञ्च रसमुपजीवामो मित्रावरुणावेव स्वेन भागधेयेनोपधावति तावेवास्मा अन्नं प्रगच्छतोन्नाद एव भवत्यपाञ्चोषधीनाञ्च सन्धावालभत उभयस्यावरुद्धे शाखो योपो भवति द्वेष्येते देवते समृद्धे मैत्रग्विश्वेतमालभेत वारुणं कृष्णं योगामगावेयन्मैत्रो भवते मित्रेणैवास्मे वरुणगुं शमयति यद्वारुणः साक्षादेवेनं वरुणपाशान् मुञ्चत्युदगदेतासुर्भवति जीवत्येव देवा वे पुष्टिन्ना विन्दन्तां मिथुने पश्यन्तस्यान्नतमराधग तावश्विनावब्रूतामावगौरवा येषामेतस्यां वदद्धमति साश्विनोरेवा भवत्यः पुष्टिकामस्य स एतामाश्विनीं गमीं भगामालभेताश्विनावेव स्वेन भागधेयेनोपधावते तावेवास्मिन् पुष्ट्यं धत्तः पुष्यति प्रतिगापशुभिः आश्विनन्धों मरललाममालभेत गोदरब्राह्मणः सोमं विपासेदश्विनो वे देवानां सोमपावास्ता तोपश्चा सोमपेथं प्राप्नुतामश्विनावेतस्य देवता गोदरब्राह्मणः सोमं विपासत्यश्विनावेव स्वेन भागधेयेनोपधावति तावेवास्मे सोमपेथं प्रगच्छत पैनकुं सोमपेथो नमति यद्धूम्रो भवति धूम्रिमाणमेवास्म वहन्ति ललामो भवति मुखत एव अस्मिन् तेजो दधाति वायव्यङ्गो मृगमालभेत यमजघ्निवागुं समभिषेकं शेखरपूता वा एतं वा गच्छते यमजघ्निवागुं समभिषेकं सन्ति वा गुरुवे देवाना यमजघ्निवागुं समभिषेकं सन्ति नैषग्राम्यः पशुरनारण्यो यद्गो मृगो नैवेशग्रामेणारण्ये यमजघ्निवागुं समभिषेकं सन्ति वा गुरुवे देवानां पवित्रं वागुमेव स्वेन भागधेयेनोपधावते त एवेनं बपगिति पराजीवा एतस्मिव्युच्छन्ते व्युच्छति तमः पाप्मानं प्रविशति यस्याश्विनेशस्य माने सूर्यो नाविर्भवति सौर्यं बहुरूपमालभेताममेवादित्यग्स्वेन भागधेयेनोपधावते एवास्मात् तमः पाप्मानमुपहन्त्य प्रतीत्यस्मै व्युच्छन्ते व्युच्छत्यपतमः पाप्मानकुं हते इन्द्रं वा विष्णुतस्परेन्द्रं नरो मरुतो गिद्धवो दिवो गावशर्म भरेष्विन्द्रकुं सुहवकुं हवामहे कुं होमचकुं सुकृतन्दै व्यञ्जनम् अग्निं मित्रं वरुणकुं सातके भगन्त्या वा पृथिवी मरुतस्मस्तके ममत्तु नः परिद्मावसरः ममत्वातो अपामृषण्मान् शीतमिन्द्रापर्वतागमन्नस्तन्नो विश्वे वरवस्किन्दु देवाः प्रियापो नाम हुपेतुराणाम् आगत्रपन्मरुतो अवावशानाः शगसे कंभानभिस्तम्यमिक्षरेते रश्मिभिस्तरक्त्वभिः सुखादगः एवाहीमन्तयिष्मिनोऽभिरवो विद्रे प्रियस्य मारुतस्तु धाम्नः अग्न्यः प्रथमो वसुभिर्नो व्याच्छोमो रुद्रेभिरभिरक्षितत्मना इन्द्रो मरुद्भिरुतधातृणोत्वादित्यैर्नो वरुणस्तकुं शिशातो सन्नो देवा वसुभिरग्न्यस्तकुं सोमस्तनोभिरुद्रिगाभिः समिन्द्रो मरुद्भिर्यज्ञिके सुमादित्यैर्नो वरुणो जज्ञपते यथादित्या वसुभिस्सम्भभो वरुणरुद्भिरुद्राः समजानताभिः एवातृणामन्नहृनिगमाना विश्वे देवाः समनसो भवन्तो कुत्राचिद्यस्ति समृतोरन्वारणोन्रशतने अर्हन्तश्चिद्यमिन्धते संजनगन्धिजन्तवः संगतिशोभनामहे सुगं हव्यामानुषाणां तद्युम्नस्य शपसऋतस्य रश्मिमादते यज्ञो देवानां प्रत्येति सुम्नमादित्यासो भवतां रणगन्तः आवोर्वाची सुमतर्पप्रत्यातगुंहोश्चिद्यावरिवावित्तरासते शुचिरपस्वगवसादब्धोपक्षेति वृद्धभगाः सुवीरः न कृष्णां घ्रान्त्यन्तितो न दूरात्य आदित्यानां भवति प्रणीतो धारयन्त आदित्यासोचकत्स्था देवा विश्वस्य भुवनस्य गोपाः दीर्घादिगो रक्षमाणा स्वर्गमृतावानस्तगमानारणानि तिस्रो भूमेर्धारयन्त्रेकमृतद्यून्त्रेणि व्रता वितथे अन्तरेषां तेनादित्यामहि वो महेत्वं ततर्गमन्वरणमित्रचारो त्यान्नक्षत्रिगागमव आदित्यानि याचिषामहे मणिकाकुमभिष्टके दक्षिणाविचिकितेन सव्यान प्राचीनमादित्यानो तपस्या पाक्याचिद्वसवोधेर्याचिद्युष्मानीतो अभिगञ्ज्योतिरश्याम् आदित्यानामवसानोतनेन तक्षेमहि शर्मनाशन्तमेन अनाकास्त्वे अदितित्वे तुरासङ्गिमङ्ग्यग्यन्दधतुश्लोकमानाः मम्ने वर्णश्रुधेहवमद्या च मृडग त्वाममस्युराजके त्वागामि ब्रह्मणा वन्दमानस्त्वाशा आस्ते यजमानो हविर्भिः अहेणमानो वरुणेह बोद्धिदेशकुं समान आगः प्रमोषीः वागव्यं प्रमोषीः हरिः ओम्।